अष्टाविंशति विष्णुनाम स्तोत्रम् मत्स्य कूर्मं वराहं च वामनं च जनार्दनं गोविन्दं पुण्डरीकाख्यं माधवं मधुसूदनं पद्मनाभं सहस्राख्यं वनमालिं हलायुधं गोवर्धनं ऋषिकेशं वैकुण्ठं पुरुषोत्तमं विश्वरूपं वासुदेवं रामं नारायणं हरिं दामोदरं श्रीधरं च वेदांगं गरुडध्वजम् अनन्तं कृष्णगोपालं जपतो नास्ति पाचकं गवां कोटिप्रदानश्च अश्वमेध शतस्य च कन्यादानं सहस्राणां फलः प्राप्नोति मानवम् अमायां वा पौर्णमास्याम् एकादश्यां तथैव च संध्याकाले स्मरेत् नित्यं प्रातःकाले तथैव च मध्याह्ने च जपेत् नित्यं सर्वपापैः प्रमुच्यते।